निरन्तरायै नमः निरन्तरायै नमः निष्कारणायै नमः निष्कारणायै नमः कलङ्कायै नमः कलङ्कायै नमः निष्कलङ्कायै नमः निष्कलङ्कायै नमः निरुपाधये नमः निरुपाधये नमः ईश्वरायै नमः ईश्वरायै नमः निरीश्वरायै नमः निरीश्वरायै नमः निरागायै नमः गायै नमः निरागायै नमः निरागायै नमः रागमतन्यै नमः मतन्यै नमः रागमतन्यै नमः रागमतन्यै नमः निर्मदायै नमः निर्मदायै नमः मदनाशिन्यै नमः नाशिन्यै नमः मदनाशिन्यै नमः मदनाशिन्यै नमः निश्चिन्तायै नमः चिन्तायै नमः निश्चिन्तायै नमः निश्चिन्तायै नमः